गणपतिगुंह वामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्तदानशृण्वन्योति सीदसादनं प्रणो देवी चरस्व देवाजे देवि सरस्वदेवाजे फलवाजिनीवदेत्रवधू गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओ सः नावतु सह न उभुनक्तु सः वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्दिषावहै ॐ शाति शाति ॐ नमो भगवते वासुदेवाय ॐ नमो नारायणाय श्रीविष्णुसहस्रनामस्तोत्रम् ॐ शुक्लां विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिषद्याः परशदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्तेः स्पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वैब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे विष्णवेय भूभृदे अनेकरूपरूपाय विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्भाय नौवाच श्रुत्वा धर्माणशेषेण पावनानि च सर्वशः युधिष्ठिरश्चान्दनवं पुनरेवाभ्यभाषदा श्रीयुधिष्ठिरौवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्दः कं कमर्चन्दः प्राप्नुयुर्मानवा शुभं को धर्मः सर्वधर्माणा भवदः परमो मदः किं जगन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्दं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्य यजमानस्तमेवजा अनादिनि धनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखाधिको भवेद् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मो अधिगतमो मदः यद्भक्त्या पुण्डरीकाक्षं सवैरर्चे नरः सदा परमं यो महत्तेज परमं यो महत्तव परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिदा यतः सर्वाणि भूतानि भवन् द्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपदे विष्णोर्नाम सहस्रं मे शृणुपापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो तथा देवो भगवान् देवकीसुधा शक्तिर्देवगिनन्दनः तृसामाहृदयम् तस्य शान्त्यर्थे वियुज्यते विष्णुं विश्नम जिष्णं महाविष्णुं प्रभ महेश्वरम् अनेकरूप नमामि पुरुषोत्तमं केशवः पादु मे पादु ಜಗೆ ನಾರಾಯನೋಮಮ ಮಾಧವೋೇಕ ಡಿಂಬಾದು ಗೋವಿ್ ದೋಗು ಹೆಮೆ ಜ ನಾಿ್ ವಿಷ್ಣುಸ್ತು ೇಪಾದು ಡರ್ದು ೂಧನಹ, ಉರಸ್ರವಿಕ್ರಮ ಫ್ಪಾದು خದ ಎಂಬಾದುವಾಮನಹ ಸ್ರೀತ ರಫ್ಪಾದು ಕಂಡం ಹೃಷಿ ೇಶೋಮುಕం್ಮ ಪ್ನನಾಪಸ್ತು ನನೆ ಶಿರೋ ದಾಮೂದರೋ ಮಮ ඒವ ಮೇದಾನಿ ನಾಮಾನಿ ಜಬකාಲೆ විಿශೇಶದಹ ವನ್యಸೇದಾත්್ ನ ರಕ್ಾರ್ಥం ಸರ್ವ ಮంಗಳಸಿತ್ತೆ. ಅಸ್ಿ ಸ್ರ ವಿಷ್ನೋದಿ್ಸ. श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवदा अमदांशुद्भवो भानुरिकीनन्दनसृष्टेति शक्तिः उद्भवक्षोभणो देवैति परमो मन्द्रः शङ्खभृन्दकी चक्रीति कीलकं शार्ङ्गधन्वागदाधर इत्यस्त्रं रथाङ्गोभ्य सुखं त्रिसामः कवचम् आनन्दं परब्रह्मेदि योनिः ऋदुस्सुदर्शनः कालैदि श्रीविश्वरूपैदि ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकदे मौक्तिकानां माला क्लुप्ता सनस्तस्फटिगमणिनिभैर्मक्तिकैर्मण्डिताङ्गः विरचितैर्मुक्तपीयूषवर्षैः ആനന്ദീന പുനിയദരി നളിനഗതാശങ്കർമുക്കുന്ദൂസ് പാദ യസ നാഭർവിയതരനിലശ്ചന്ദ്രസൂര്യൗച നേത്രേ കർണവാശിർമുഖമി ദഹനോ എസ് വാസ്തേമ അന്ധസ്ഥ വിശ്വം സുരനരഗോ ഭിഗന്ധർവദൈദ്യൈ ചിത്രം ജം ജമ്യേതം ത്രിഭുവനവുഷം വിഷ്ണുശം നമി शान्ताकारं भुजगचयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगि वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोत्पासिताङ्गं पुण्योपेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्गचक्रं सकिरीडकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सखारवशस्थलचोऽपि कौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनो अम्बुदश्याममायदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ नमो वासुदेवाय ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृत्भूतकृत्पावो भूतात्मा भूतभावनः भूतकृत्भूतभृत्पावो भूदात्मा भूतपावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषस्साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेधाप्रधानपुरुषेश्वरः नारसिंहवपुश्रीमान् केशवः पुरुषोत्तमः सर्वश्चर्वशिवस्ताणुर्भूताधिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवप्रभुरीश्वरः स्वयंभूशम्भुरादित्यः पुष्कराक्षो महासनः अनादिनिधनो धादाविधा दाधा दुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनस्तुष्टस्तविष्टस्तविरोध्रुवः अग्राह्यशाश्वतकृष्णो लोकिताक्षप्रदर्दनः पवित्रं मङ्गलं वरम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी धन्वि मेधाविक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञकृतिरात्मवान् सुरेशरणं शर्मा विश्वरेधा प्रजाभवः अहः संवत्सरो व्याळ्प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धस्सिद्धिस्सर्वाधिरचितः वृषा कपिरमेयात्मा सर्वयोगविनसृतः वसुर्वसुमनाः सत्यसमात्मा समात्मा संमिदस्समगा अमोघः पुण्डरीकाक्षो वृषकर्मा विर्ष वृषाकृतिः रुद्रो बहुश्रफर्विषयो निःशुजिश्रवाः अमृतशाश्वतस्ताणुर्वरारोहो महातपाः सर्वगः सर्वविद्वान् विश्वक्सेनो जनार्दना वेदो वेद वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोगात्यक्षसुरात्यक्षो धर्मात्यक्षकृदाकृदाः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजा भ्राजिष्णुर्भोजनं भोक्ता सविष्णो जगदादिजगा अनखो विजयो जेदा विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः

मनोहंसुवर्णो भुजगोत्तम हिरण्यनाभनाभः प्रजापतिः अमृत्युः सर्वदृसिंह सन्धादा सन्धिमा स्थिरः अजो दुर्मश्रणशास्ता विश्रुतात्मासुरारिः गुरुर्गुरुदमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्रग् वाचस्पदीरुदारथीः अग्रणेर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्था विश्वात्मा सहस्राक्षःसहस्रपाद् आवर्तनो न वृत्तात्मा संवृद्धसंभ्रमर्दनः अहस्संवर्तको वन्यनिलोधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वतृक्विश्वभुग्गिभुः सत्कर्ता सत्कृदस्साधुर्जह्नो नारायणो नरः असंख्येयोऽप्रमेयात्मा विशिष्टशिष्टकृत्युजी सिद्धार्थसिद्धसङ्कल्पस्सिद्धिदस्सिद्धिसाधनः वृषा हि वृषभो वर् विष्णुविषपर्वा वृषोदरा वर्धनो वर्धमानस्य विविक्तश्रुतिसागरः वाग्मी वाग्मीमहेन्द्रो वसुधो वसुः नैगरूपो बृहद्रूप शिबिविष्टः प्रकाशनः ओजस्तेजो दिधितरः प्रकाशात्मप्रदापनाः वृत्थस्पष्टाक्षरो मन्त्रश्चन्द्रां सुर्भास्करद्विती अमदाशुद्भवो भानुश्चशबिन्दुस्सुरेश्वर औषधं जगदस्सेतुसत्य धर्मपराक्रमः भूतभव्यभवन्नादः पवनः पावनो नलः कामः कामकृत्तान्तः कामः कामः യുഗാതികൃദ്യുഗാവർത്തോ നൈകമായോ മഹാശന അദൃശ്യോ വ്യക്തൂപ സഹസ്രജിതന്ദജിത് ഇഷ്ട്ടോ വിശിഷ്ടശിഷ്ടേ ശിഖണ്ഡീനകുശോധ വിശബാഹുഹീധര അച്ഛത പ്രധപ്രാണപ്രാണദോവാസവാനജാം നിധി അധിഷ്ടമപ്രമത്ത പ്രതിഷ്ഠിത സ്കന്ധ സ്കന്ദധരോധു വരദോ വായുവാഹന വാസുദേവോ ബൃഹദ്ഭാനോ ദ പുരന്ദര അശോകസ്തണസ്തരശ്ശൂരശ്ശൗര്യജനേശ്വര അനുകൂലശ്ചാവർത്തത്മനിഭീക്ഷണ പത്മനാഭോ അരവിന്ക്ഷ പത്മഗർഭശരീരൃദ്ധോ വൃത്ഥാത്മാ മഹാശോകരുടസ്സുജുലശ്ശരഭോ ഭീമസ് സമയജ്ഞോ ഹർഹരിലക്ഷണലക്ഷണോ ലക്ഷ്മിതിയ

तुष्टः पुष्टः शुभेषणः रामो विरामो विरदो मार्गो नेयोनयोनयः वीरशक्तिमदा श्रेष्ठो धर्मो धर्मविदुत्तमः वैगुण्डस्पुरुषः प्राणप्राणस्प्राणदः प्रणवस्पृदु हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरथोऽक्षुजः ऋतुस्तुदर्शनकालः परमेष्टिपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुः प्रमाणं बीजमव्ययम् अनर्थो महाकोशो महाभोगो महाधनः अनविनस्तविष्टोभूर्धर्मयोपो महामघः नक्षत्रनेमि नक्षत्रि क्षमक्षामः समेहनः यज्ञयज्ञो महेज्ञश्च क्रतुसत्रं सदा गदिः सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुहृदस् सुमुखसूक्ष्म सुघोषः सुखदः सुहृद मनोहरोजिदक्रोधो वीरबाहुविदारणः स्वापनस्वचो व्यापी नैकात्मो नैकर्मकृद वल्सरो वल्सरो वल्सि रत्नगर्भोधनेश्वरः धर्मकृधर्म गद्धर्मे सदशक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधादा कृतलक्षणः गभस्तिनेमि सत्त्वस्त सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवगुरुः उत्तरो गोपधर्गोप्ता ज्ञानगम्यपुराधनः शरीरफूत कबीन्द्रो भूरिदक्षिणः सोमपो अमृतोरिजित्पुरुसप्तमः विनयोजे सत्यसन्दो दाशार्हस्सात्सदाम्बदिः जीवो विनय साक्षी मुकुन्दोऽमित विक्रमः अम्भो नितिरनन्दात्मा महोदयोऽन्तगः अजो महा ह्यः स्वाभाव्यो जिदामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपदिः त्रिपदस्त्रचाध्यश्चो महाशृङ्गकृतान्धगद महावराहो गोविन्दस् सुषयणः कनगाङ्गरी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधस्वाङ्गो जिदकृष्णो वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगवान, भगानी आदित्यरादित्य सकृष्णोर्गति सत्तमां सुधन्डपरशुर्दारुणो द्रविणपदः दिवक्स्पृक् सर्वदृक्व्यासो वाजस्पतिरयो निजः हृसाम साम गः साम नर्वाणं भेषजम्भिषग निष्ठा शान्तिः परायणम् शुभाङ्गान्तिद्रष्टा कुमुदकबलेशय वोहिदो गोप दिर्गोता वृषभाक्षो वृष प्रिय अनीर्तिवृत्तात्मा संक्षेप्ता क्षेम खर्चिव श्रीवत्सवक्षवास श्रीपति श्रीमदावर श्रीध श्रीश्रीनिवास श्रीनिश्री विभाव श्रीधर श्रीघरश्रेय श्री मंलोकत्रश्रय सक्षश्चद आनंदो नंदर्ज्योतिर्गणेशर विजिदात्धेम सत्कृति चिन्ह उदीर्णः सर्वत चक्षुरनीशतस्थिरः भूषयो भूषणो भूदर्विशोकशोकनाशनः अर्चिष्मानर्चितकुम्भो विशोधनः अनिरुद्धो विशो अप्रदृधः प्रद्यप्नो अमितविक्रमः कालनेमिनिः वीराशौरिशूरर्जनेश्वरः त्रिलोकात्मत्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामबाला कामिकान्तगदागमः अनिर्देशपुर्विष्णुर्वीरो अनन्दोधनञ्जयः ब्रह्मण्यो ब्रह्म कृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगा महाकृतुर्महायज्वा महायज्ञो महाहविः रणीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेधा वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गदी सद्गदि सत्ता सत्फूदि सत्परायणः शूरसेनो यदुश्रेष्ठस्सन्निवासस् सुयामुनः పూదా వాసో వాసు సర్వాసులయో అనిల దర్పహా దర్పదో దృప్తో దుఃఖరోధాపరాజిద విశ్వమూర్తిర్మహామూర్తిర్దీప్తమూర్తిరమూర్తిమాన్ పదమనుత్తమం ఏగో నైగ పదమను ఏకో నైక సవక్క పదమనుతమం లోదో మాధవో భక్తవత్సల हिरण्यवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गिरिः वीरः विषमशून्यो हृदा स्वामी त्रिलोकतृग सुमेधा मेधयो सत्यमेधाधराधराः तेजोवृषद्युदितरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्च दुर्बाहुश्चतुर्व्यूहश्च दुर्गतिः चतुरात्मा च दुर्भावा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्ग सुतन्दुतन्दुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमाः उद्भव सुन्दरः सुन्दो रत्ननाभस्सुलोचनः अर्को वाजस न शृङ्गि जयन्दस्सर्वविजयी सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः स्पर्जन्यः पावनो निलः अमदाशोमतवभुः सर्वज्ञः सर्वतोमुखः सुलभसुभदस्सिद्धशत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरश्वत्थच्चाणूरान्ध्रनिषूदनः सहस्रार्चि सप्तजिह्वासप्तैध सप्तवाहनः अमूर्तिरनखो अजिन्त्यो भयकृत्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणप्रर्गुणो महान् अधृतस्वधस्वस्या प्राग्वं शोवंशवर्धनः भारभृत्कथितो योगी योगी स सर्वकामदः आश्रमश्रमणक्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डौ दमैदादमः अपराजितः सर्वसहो नियन्दा नियमोयमः सत्त्ववान् सत्यधर्मपरायणः सत्यसत्यधर्मपरायणः अभिप्रायप्रियार्होर्हप्रियकृत्प्रीतिवर्धनः विहाय सखदर्ज्योतिसुर्यजुर्हुदपुगिपुः रविर्विरोचनः सूर्य सवितारविलोचनः आनन्दो हुद फुक्फोक्ता सुखदो नैगजोऽग्रजः अनर्विण्णः सदामर्षि लोगाधिष्ठानमद्भुदः सनात्सनादनत्तमः कपिलकभिरव्ययः स्वस्ति धस्वस्ति धस्वस्ति स्वस्ति फुक्स्वस्ति दक्षिणः अरौद्रः कुण्डलीचक्रीविक्रम्युजितशासनः शब्दादिकश्शब्दसखशिशिरश्वरीगरः अक्रूरः पेशलो दक्षो दक्षिण दक्षिण क्षमिणां वरः विद्युत्तमो वीदभयः पुण्यः श्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः आरक्षणस्सन्दो जीवनः पर्यवस्थितः अनन्दरूपोऽनन्दसृजितमन्नुर्भयापहा चतुरश्रोगेभीरात्मा विदिशो व्याधिशो दिशः അനദിപ്പൂർഭുവീസുവീരോരുചിംഗദ ജനനോജന ജന്മാർ പരാ ആധാരളയോ പുഷ്പാസ്പജാഗരാ ഊർധ സത്പദാചാരാണദ പ്രണവസ് പണ പ്രമാണം പ്രാണനിലയ പ്രാണജീവന തദേഗാത്മാ ജന്മ മൃത്യുചരാധിഗൂർഭുവാസുസ്തവിദസ് പ്രവിതമഹ് പയജ്വാ യോ യ यज्ञवाहनः यज्ञकृद्यज्ञकृद्यज्ञ यज्ञफुग्यसाधनः यज्ञान्तकृद्यज्जगुह्यमन्नमन्नादये वजा आत्मयोनिस्वयं जातो वैखानः सामगायनः देवगीनन्दनः स्रष्टा शिधिशःपापनाशनः शङ्खृन्नन्दकीचक्रीशार्गधन्वागदाधराः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः ി ശി ചക്ീ ചന്ദകീ ശ്രീമെന്നായണോ വിഷ്ണുവാസുദേവോഭിരക്ഷ കീർത്തേശവസ മഹാത്മന സഹസ്രം ദിവ്യനം അശേഷേണ പ്രകീർത്തി ശൃണു നിത്യം യശാ പരികീർത്തേത് നശുഭം പ്രാനുയാസോ മുത്രേ ഹചമാനവ वेदात ब्राह्मण से क्षत्रि विजयी भवे वैशोधन समृद्ध से शूद्र सुगम धर्मार्थी प्राप्निया धर्मार्थी चाथमाया काम वापनिया कामी प्रजाथी चाप्निया प्रजा भक्ति सदोस्ताय शुद्धि सद्गत मनस सहस्रम वासुदेव नादल प्रकर्त यश प्राप्नोति विपुल याद प्राधान्यमे च अचलां श्रेयमा श्रेय प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्य रोगो द्वितिमान् बल्लरूपगुणान्युदा रोगार्थो रो मुच्यते रोगाद्बद्धो मुच्येदबन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतिद्रत्तासु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्निधः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणम् सर्वपापविशुद्धात्मा यादिः ब्रह्मसनातनं न वासुदेव विद्यते क्वचिद् जन्ममृत्युचरा व्याधिभयं नैवोपजायते इमं स्तवमधीयान्ना सत्ता भक्तिसमन्य युज्येदात्मसु कक्षान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न ना लोभो नाशुभामदीः पवन्दिकृतपुण्यानां भक्तानां पुरुषोत्तमे दौसतन्त्रार्कनक्षत्रा खन्दिशोभूर्महोदधिः असुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरकराक्षसम् जगद्वशेव तदेदं कृष्णस्य सजराचरम् इन्द्रियाणि मनोबुद्धिसत्त्वं तेजोबलं धृति वासुदेवात्मकन्याहुक्षेत्रं क्षेत्रज्ञे व्यजा सर्वागमनामाचारप्रथमं परिकल्पदे आचारप्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषयपितरो देव महाभूतानि धाधवा जङ्गमा जङ्गमं चेदं जगन्नारायणोद्धवम् योगोज्ञानं तदासाङ्ग्यं विद्याशिल्पादिकर्मजा वेदशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णोर्महद्भूतं पृथक् भूतान्यनेकषः त्रीं लोगान् व्याप्यभूतात्मपुङ्क्ते विश्वपुगव्ययः इमं स्तवं भगवतो विष्णुव्यासेन कीर्तितं पठेद्यैच्छत्पुरुषश्रेयप्राप्तुं सुखानि जा विश्वेश्वरं जतं देवं जगत्प्रभुमव्ययं भजन् दिये पुष्कराक्षं न देहान्दिपराभवम्

సోహమే శ్లోక స్వ సంశయ స్థుత ఏ నశయ వాసనాద్వాసు వసు వాసిదం భువనత్రభూత నివాసోసి వాసుదేవనమోస్ నమోస్ ఓం నమ ఇది శ్రీపావతి వాజ కనోపాయ విష్ణు నామ సహస్రకం പഠ്യതേ പണ്ഡിതൈർനിം ശ്രോതമിച്ചാമ്യഹം പ്രഭോ ശ്രീശ്വര ഉച ശ്രീരാമ രാമ രാമേധീരമേ രാമേ മനോരമ സഹസ്രനമ ദുല്യം രാമ നമ വരാനേ ശ്രീരാമ രാമ രാമേധി രമേ രാ മനോരമ സഹസ്രനമ ദല്യം രാമ നമ ശ്രീരാമ രാമ രാമേധി രമേ രാമേ മനോരമ സഹസ്രനമതൃ്യം രാമ നാമ വരാന നമ ഇതി ായ സഹസ്രമൂർത്ത സഹസ്രപാദിശി ഭാഗവേ സഹസ്രനം പുരുഷായ ശാശ്വത സഹസ്രകോടീയുഗാരണേ നമ സഹസ്രകോടീയുഗാരണേ നമോ നമ സം यत्र योगेश्वरकृष्णो यत्र पार्थो धनुर्धरा तत्र श्रीविजया भूतध्रुवा नीतिर्ममा श्रीभगवानुवाच अनन्याश्चिन्तयन्दो मां ये जनापर्युभासदे तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृता धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ताविषण्णा शिलाश्चीदाघोरिश्च व्याधिषु वर्तमाना സങ്കീർത്തിനാരായണ ശബ്ദമാത്രം ഇത് ശ്രീമഹാഭാരനുശാസനിമയുധിഷ്ട శ్రీ విష్ణు దివ్య సహస్రనామస్తోత్రం సంపూర్ణం కాయన వాజ మనసేంద్రియర్వా బుద్ధ్యాత్మనా వా ప్రకృతి స్వభావా కరోమద్ సకలంబరస్మై నారాయణాయని సమర్పయా సదాశివాది సమర్పయా జగదంబి సమర్పయా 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 సర్వ సమర్పయా ఓ శాంది చ शान्तिः गुरुकटाक्षं सम्पूर्णम्